దశకం 21 నారాయణాఖిలగురు భగవన్నమస్తే సర్వత్ర గోవిందనామ సంకీర్తనం గోవింద గోవింద శ్రీహరయే నమః. మధ్యోద్భవే భువయిలావృతనామ్ని వర్షే గౌరీ ప్రధానవనితా జనమాత్రభాజీ శర్వేణ మంత్రనుతిభిः సముపాస్యమానం సంకర్షణాత్మకమధీశ్వర సంశ్రయే త్వాం భద్రాశ్వనామకయిలావృతపూర్వవర్షే భద్రశ్రవోభిర్ఋషిభిः పరిణూయమానం कल्पान्तगूढनिगमोद्धरणप्रवीणं ध्यायामि देवहयशीर्षतनुं भवन्तम् ध्यायामि दक्षिणगते हरिवर्षवर्षे प्रह्लादमुख्यपुरुषैः परिवेश्यमानम् उत्तुङ्गशान्ततवलाकृतिमेकशुद्ध ज्ञानप्रदं नरहरिं भगवन् भवन्तं वर्षे प्रतीचि ललितात्मनि केतुमाले लीलाविशेषललितस्मितशोभनाङ्गम् लक्ष्म्या प्रजापतिसुतैश्च निषेव्यमानं तस्याः प्रियाय धृतकामतनुं भजे त्वां रम्येऽप्युदीचि खलु रम्यकनाम्नि वर्षे दद्वर्षनाथमनुवर्यसपर्यमानं भक्तैकवत्सलममत्सरहृत्सुभान्तं मत्स्याकृतिं भुवननाथ भजे भवन्तं वर्षं हिरण्मयसमाह्वयमौतराहम् आसीनमद्रिधृतिकर्मटकामटाङ्गं संसेवते पितृगणप्रवरोर्यमायं तं त्वां भजामि भगवन् परिचिन्मयात्मन्. किं चोत्तरेषु कुरुषु प्रियया धरण्या संसेवितो महितमन्त्रनुतिप्रभेदैः गिरिष्टवर्ष्मा त्वं पाहि विज्ञनुतयज्ञवराहमूर्ते यां यां दिशं भजति किं पुरुषाख्यवर्षे संसेवितो हनुमता दृढभक्तिभाजा सीताभिराम परमाद्भुतरूपशाली रामात्मकः परिलसन् परिपाहि विष्णु श्रीनारदेन सह भारतखण्डमुख्यैस्त्वं संख्ययोगनुतिभिः समुपास्यमानः आकल्पकालमिह साधु जनाभिरक्षी नारायणो नरसकः परिपाहि भूमन् प्लाक्षेर्करूपमहिषाल्मल इन्दुरूपं द्वीपे भजन्ति कुशनामनिवह्निरूपं क्रौञ्चेम्बुरूपमतवायुमयं च शाके त्वां ब्रह्मरूपमयि पुष्करनाम्नि लोकाः सर्वैर्ध्रुवादिभिरुडुप्रकरैर्ग्रहैश्च पुच्छादिकेष्ववयवेष्वभिकल्प्यमानैः त्वं शिंशुमारवपुषा महतामुपास्य सन्ध्यासुरुन्धिनरकं मम सिन्धुषायिन् पातालमूलभुविशेषतनुं भवन्तं लोलैककुण्डलविराजिसहस्रशीर्षं नीलाम्बरं धृतहलं भुजगाङ्गनाभेर्जुष्टं भजे हरगदान् गुरुगेहनाथ. सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द.